श्री लक्ष्मी हृदय स्तोत्रम्। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये 12। प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तास्तथैव भजाम्यहं, मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये 12। प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं। तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना। सर्वाभीष्टफलप्रदेति सततं नामानि ये 12। प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं। तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये 12 प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये 12 प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना। सर्वाभीष्टफलप्रदेति सततं नामानि ये 12 प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये 12। प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना सर्वाभीष्टफलप्रदेति सततं नामानि ये 12। प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं, मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना। सर्वाभीष्टफलप्रदेति सततं नामानि ये 12 प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम द्वितीयम् अमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं सारङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मीः। द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना। सर्वाभीष्टफलप्रदेति सततं नामानि ये 12। प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं सारङ्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीः पद्मा कमला मुकुन्दमहिषी लक्ष्मी त्रिलोकेश्वरी मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना। सर्वाभीष्टफलप्रदेति सततं नामानि ये 12। प्रातः शुद्धतरः पठन्त्यभिमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहं काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इत्येतद्गोस्पतिप्रोक्तं लक्ष्मीहृदयमुत्तमं तौलौ स्नात्वा तु कावेर्यां जपेत् श्रीवृक्षसन्निधौ। तौलौ सह्योद्भवातीर्थे श्रीरङ्गे स्नानमाचरन् जपेत्तत्कमलास्तोत्रं सर्वान् कामान् वाप्नुयात्। ये यथा मा प्रपद्यन्ते तांस्तथैव भजाम्यहं। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्द। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान् येवमावर्तयन्तो नावर्तन्ते दुरितपवन प्रेरिते जन्मचक्रे।